हरे कृष्ण श्रीमन्नारायणीयं दशकं 90 वृकभृगुमुनिमोहिन्यम्बरीषादिवृत्तेषु अयि तव हि महत्त्वं सर्वशर्वादिजैत्रं स्थितमिह परमात्मन्निष्कलार्वागभिन्नं किमपि यदवभातं तद्धिरूपं तवैव मूर्तित्रयेश्वर सदाशिवपञ्चकं यत् प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकतनुं तव विष्णुमाहुः धाता तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकारा चेष्टादिकञ्च तव शङ्करनाम्नि मूर्तौ तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः शंसन्त्युपासनविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणं श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाती त्वन्निष्ठमेव स हि नाम सहस्रकादि व्याख्याद्भवस्तुति परश्च गतिं गतोऽन्ते मूर्ते त्रयातिगमुवाच च मन्त्रशास्त्रम् आदौ कलाय सुषमं सकलेश्वरं त्वां ध्यानं च निष्कलमसौ प्रणवे खलुक्त्वा त्वामेव तत्र सकलं निजगादनान्यं समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपद त्रिभागतः परं पदं ते कथितं न शूलिनः यद्ब्रह्मकल्पे इह भागवतद्वितीया स्कन्धोदितं वपुरनावृतमीशदात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधवः शिवपरोऽपि पुराणसारे ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृतवानधिकारी हेतोः स्कान्दादिकेषु तव हानिवचोऽर्थवादैः भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेधार्थवादगतयः खलु रोचनार्थाः स्कान्धादिकेषु बहवोऽत्र विरुद्धवादाः त्वत्तामसत्त्वपरिभूत्युपशिक्षणाद्याः यत्किञ्चिदप्यविदुषापि विभो मयोक्तं तन्मन्त्रशास्त्रवचनाद्यभिदृष्टमेव व्यासोक्तिसारमय भागवतोपगीता क्लेशान् विधूय कुरु भक्तिभरं परात्मन् श्रीकृष्णाय परब्रह्मणे नमः नारायण अखिलगुरो भगवन्नमस्ते।